ओम मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र तद्धितप्रकरणस्य अपत्याधिकारप्रकरणे स्मः। अस्य प्रकरणस्य 31 पाठः गतपाठः अस्माकं क्रमे सम्पन्नः। तस्मिन् पाठे सर्वादौ अस्माभिः तत्र आगस्त्यकौण्डिन्ययोरगस्त्यकौण्डिनच इति सूत्रे कौण्डिन्यशब्दसम्बन्धि उदाहरणं कुण्डिनाः इति साधितं। तत्र प्रकृतेः कुण्डिन इत्यस्य स्थाने कुण्डिनच् इति चित् आदेशः भवति। अपि च ततः तस्य बहुवचने प्रत्ययस्य लुक् भवति, ञयः लुक् भवति, कुण्डिनाः इति रूपं तत्र निर्मीयते। तदनन्तरं सूत्रं पठितम् अस्माभिः राजश्वशुराद्यत् इति। नाम राजन् इति शब्दात् श्वशुर इति शब्दात् च यत् इति प्रत्ययः भवति। तत्र च राज्ञो जाता वेवेति वाच्यम् इति किञ्चन वार्तिकमपि अस्माभिः पठितं। नाम राजन् शब्दात् जातौ एव यत् प्रत्ययः इति। ततः अनन्तरं तत्र नस्तद्धिते इत्यनेन टिलोपप्राप्तेः निषेधः, नाम टिलोपः न भवति। तदर्थं सूत्रं पठितम् अस्माभिः ये चाभावकर्मणोः इति। तत्रैव अपरं सूत्रम् अन् इति एताभ्यां सूत्राभ्यां तत्र राजन्यः राजनः इत्यादिषु प्रयोगेषु नस्तद्धिते इत्यनेन प्राप्यमाणः टिलोपः वारितः। अर्थात् अन् इति टिभागस्य प्रकृतिभावः एव स्थितः। तदनन्तरं सूत्रं पठितम् अस्माभिः संयोगादिश्च इति। तस्य नाम संयोगादिः यः इन् भवति सः प्रकृत्या तिष्ठति अणिपरतः। अयमपि नस्तद्धिते इत्यस्य अपवादः अथवा बाधकः भवति। ततश्च चक्रिणः अपत्यं चाक्रिणः इति उदाहरणमपि दृष्टं। तदनन्तरम् अस्माभिः सूत्रम् आरब्धं नमपूर्वोपत्तेवर्मणः इति। तत्र मपूर्वः अन् प्रकृत्या न स्यात् अपत्ये अणि। इदं तत्र अन् इत्यस्य सूत्रस्य अपि निषेधकं भवति। नस्तद्धिते इत्यस्य निषेधः अन् इत्यस्य निषेधः नमपूर्वो इत्यनेन। अर्थात् नस्तद्धिते इति कार्यं नमपूर्वोपत्तेवर्मणः भवत्येव इति। यः मपूर्वः अन् भवति सः प्रकृत्या न तिष्ठति, तत्र नस्तद्धिते इति कार्यं भवत्येव इति सूत्रार्थः दृष्टः। भाद्रसामः इति उदाहरणं साधितं। वृत्तिकारेण उक्तं सौषामः चान्द्रसामः इत्यादीनि उदाहरणानि अपि अस्माभिः श्रुतानि। एतावान् विषयः तत्र 31 पाठे अस्माभिः पठितः।
गतपाठस्य अन्ते व्याख्यायाः पङ्क्तिः एवं पठिता अस्माभिः। भद्रसाम्नोपत्यम् इति विग्रहः अणिटिलोपः अनोमपूर्वत्वान्न प्रकृतिभावः इति। अद्य तावत् अपत्याधिकारप्रकरणस्य 32 पाठस्य तत्र भवति आरम्भः। अस्मिन् 32 पाठे आदौ तावत् नमपूर्वोपत्त्यवर्मणः इत्यस्मिन् सूत्रे यत् प्रत्युदाहरणं चर्चितं प्रदत्तं तस्य विषये विचारः क्रियते। तत्र मूले पृच्छति मपूर्वः किं सौत्वनः इति। नाम अयम् अन् यदा मपूर्वः भवति परतः च अपत्यार्थकः अण् भवति तदैव तत्र प्रकृतिभावस्य निषेधः अवगन्तव्यः। यदि मपूर्वत्वं नास्ति तर्हि तु प्रकृतिभावः भवत्येव इति। सौत्वनः कथयति अग्रे व्याख्याता सुत्वनः अपत्यम् इति। तर्हि अग्रे कथयति मपूर्वत्वाभावात् प्रकृतिभावः। नाम अत्र यः अन् वर्तते सुत्वन् अन्ते अन् इति टिभागः अस्ति खलु, तस्मात् टिभागात् पूर्वं म नास्ति अपि तु व इति अस्ति। अतः तत्र प्रकृतिभावः एव भवति, प्रकृतिभावस्य निषेधो न भवति। अतः सुत्वन् अण् तस्य अपत्यमिति अण्, सुत्वन् अण् आदिवृद्धिः सौत्वन् अण्, सौत्वन् अ सौत्वन सु सस्य ऋत्वे विसर्गे सति सौत्वनः इति रूपं सिद्ध्यति। एवं खलु। प्रत्युदाहरणान्तरम् अग्रे कथयति मूले अपत्ये किम् चर्मणा परिवृत्तश्चार्मणो रथः इति। एवं खलु। तत्र नाम अपत्यार्थे यदा अण् प्रत्ययः विहितः भवति तदा एव अयं प्रकृतिभावः। अथवा तत्र अन् इत्यस्य निषेधः न पूर्वो इत्यनेन, नमपूर्वो इत्यनेन। समीचीनं। तर्हि तत्र चर्मणा परिवृत्तः चार्मणः रथः इति पश्यन्तु। चर्मणा परिवृतः न तु परिवृत्तः, परिवृतः इति नाम आवेष्टितः इति। अग्रे पठिष्यते अयमर्थः। तर्हि अत्र किं कथयति परिवृतो रथः इत्यणिटिलोपः। नाम अत्र अपत्यार्थकः अण् नास्ति परतः, अत्र तु परिवृतो रथः इति अस्मिन् अर्थे अण् प्रत्ययः विहितः वर्तते। तदेव अग्रे कथयति अणः आपत्यत्वाभावात् प्रकृतिभावः। नाम आपत्यार्थकः अयम् अण् नास्ति, अयं तु परिवृतो रथः इत्यस्मिन् अर्थे विहितः वर्तते। अयञ्च अर्थः अग्रे पठिष्यते इत्युक्तमेव यदा अपत्याधिकारात् बहिः गमिष्यामः तदा। समीचीनम्। अतः अत्र मपूर्वत्वं यद्यपि अस्ति कस्य अनः चर्मन् इति खलु शब्दः, तस्य अन्ते अन् अस्ति। अतः तस्मात् पूर्वं म इति अस्ति यद्यपि, तथापि तस्य लोपः नाम तस्य अन् इत्यनेन प्रकृतिभावः भवत्येव, तस्य निषेधः न पूर्वोपत्त्यवर्मणः इति न प्रवर्तते। नाम नस्तद्धिते
इत्यस्य निषेधः अन् इति प्रवर्तते, परन्तु अनः अन् इत्यस्यापि निषेधः न पूर्वोपत्तिवर्मणः इति न प्रवर्तते इति। अतः चर्मन् अण् आदिवृद्धिः चार्मन् अ चार्मण अणत्वं चार्मण सुप्रत्ययः सस्य ऋत्वे विसर्गे सति चार्मणः एषः रथः इत्यर्थः। समीचीनम्। ततः अग्रे मूले तत्र एकं वार्तिकमग्रे वक्ष्यते, परन्तु ततः पूर्वम् एकं प्रत्युदाहरणम् इतोपि मूले अस्ति, यच्च व्याख्यात्रा न व्याख्यातम्। अस्तु, तत्र अविशेषं दृष्ट्वा नोक्तवान् स्यात्, वयं द्रक्ष्यामः। मूले पश्यन्तु। अवर्मणः किं चक्रवर्मणोपत्तिं चाक्रवर्मणः इति। नाम अवर्मणः इति कुतः उच्यते? निषेधः खलु उक्तः अवर्मणः। नाम उक्तः यः निषेधः कः? नाम अन् प्रकृत्या न स्यात् इति निषेधः वर्मन् शब्दविषये नास्ति इति अस्माभिः सूत्रपठनसमये कृतमेव, ज्ञातमेव आसीत्। अतः यद्यपि वर्मन् इति शब्दः मपूर्वत्वं भजते, ततः परतः अण इति अपत्यार्थकः प्रत्ययः अपि भवति। समीचीनं। तथापि तत्र अन् यः भवति सः प्रकृत्या न तिष्ठति। एवं खलु? किमुक्तं? मम पूर्वो अन् प्रकृत्या न स्यात्, नाम प्रकृतिभावं न प्राप्नोति इति। आम्, प्रकृत्या न तिष्ठति इति न, परन्तु प्रकृत्या एव तिष्ठति, अर्थात् प्रकृतिभावः तत्र भवत्येव। सति मपूर्वत्वे अपि सति अपत्यार्थके अणि परतः अपि। अतः चाक्रवर्मणः अपत्यं चाक्रवर्मणः इत्येव भवति। तत्र चाक्रवर्मणः अपत्यम् इति खलु विग्रहः श्रूयते। तत्र चाक्रवर्मन्, क्षन्तव्यः, चाक्रवर्मणः न चक्रवर्मणः। चक्रवर्मन् इति शब्दस्य षष्ठी अस्ति सा का? चक्रवर्मणः अपत्यम्। तर्हि मूलशब्दः कः? चक्रवर्मन् इति। ततः कः प्रत्ययः? अपत्यार्थकः अण् प्रत्ययः। तर्हि अत्र पश्यन्तु, यः अन् अस्ति सः मपूर्वत्वं भजते, तस्मात् पूर्वं म अस्ति, परतः अण् अपि अस्ति, परन्तु सूत्रे अवर्मणः इति निषेधवशात् तत्र प्रकृते यः अन् अस्ति अन्ते सः प्रकृत्या एव तिष्ठति, नाम तस्य प्रकृतिभावः भवति। नम पूर्वः इति निषेधः तत्र न प्रवर्तते। अतः अन् तथैव तिष्ठति। चक्रवर्मन् आदिवृद्धिः चाक्रवर्मन् चाक्रवर्मण ततःणत्वं चाक्रवर्मण सुप्रत्ययः सस्य ऋत्वे विसर्गे सति चाक्रवर्मणः इति रूपं सिद्धं भवति। समीचीनम्। ततः अग्रे अत्र किञ्चन वार्तिकं पठ्यते। सूत्रस्थविषयः उदाहरणं प्रत्युदाहरणं च अस्माभिः उदाहरणप्रत्युदाहरणादिसमन्वितः सूत्रस्थः विषयः तु
कश्चन परिसमाप्तः। इदानीं सूत्रसम्बद्धं यद् वार्तिकं तद्वार्तिकस्थः विषयः अस्ति द्रष्टव्यः। वार्तिकम् एवम् अस्ति, वाहितनाम्न इति वाच्यम् इति। तत्र वा इति अव्ययं भवति, हितनाम्नः इति षष्ठीविभक्तेः एकवचनं भवति, हितनाम्न इति शब्दस्य इति अव्ययं भवति, वाच्यमिति प्रथमान्तं भवति। तत्र नमपूर्वः इति प्रतिषेधः इति शेषः व्याख्याता कथयति। वाच्यं किं वाच्यम् अथवा कः वाच्यः इति चेत् नमपूर्वोपत्ये वर्मणः इति यः निषेधः उच्यते, नमपूर्वोपत्ये सः निषेधः विकल्पेन वक्तव्यः अथवा तद् निषेधविधानं विकल्पेन वक्तव्यं। कस्मात् कस्य हितनामन् इति शब्दस्य। तर्हि मूले पश्यन्तु, हितनाम्नः अपत्यं हैतनामः इत्यपि प्रयोगः भवति, भाद्रसामः इतिवत्। अस्मिन् पक्षे अन् इत्यस्य लोपः भवति नस्तद्धिते इत्यनेन। पक्षे यत्र लोपः न भवति तत्र हैतनामनः इति रूपमपि भवति। तर्हि हितनाम्नः अपत्यम् इति विग्रहे हितनामन् इति शब्दात् अणप्रत्ययः अपत्यार्थकः। हितनामन् इति शब्दं वयं पश्यन्तः स्मः। अत्र यः अन् सः मपूर्वत्वं भजते। अतः वार्तिकस्य प्रवृत्त्या एकस्मिन् पक्षे नमपूर्वो इत्यादिना अन् इत्यस्य प्रकृतिभावस्य निषेधः समीचीनम्। अर्थात् तस्य नस्तद्धिते इत्यनेन लुगेव। अतः हितनाम आदिवृद्धिः, हैतनाम हैतनाम सुप्रत्ययः सस्य ऋत्वविसर्गे सति हैतनामः इति रूपं सिद्धं भवति। पक्षे सः प्रकृत्या न तिष्ठति, पक्षे सः प्रकृत्या तिष्ठति। कः अन् नाम प्रकृतिभावं प्राप्नोति, विकल्पेन खलु उक्तम्। अतः हैतनामन् हैतनामन सुप्रत्ययः सस्य ऋत्वविसर्गे सति हैतनामनः इति उदाहरणं सिद्धं भवति इत्यर्थः। समीचीनम्। इति एतावान् विशेषः एतत् सूत्रगतः भवति। नमपूर्वोपत्त्यवर्मणः अपि च अत्र पठिते वार्तिके च एतावान् विशेषः कश्चन भवति। इदानीं वयम् अग्रिमं सूत्रं प्रविशामः। अग्रिमं सूत्रम् एवं भवति, ब्राह्मो जातौ इति। तत्र ब्राह्मः इति प्रथमाविभक्तेः एकवचनान्तं भवति, अजातौ इति सप्तमीविभक्तेः नैव सत्यम्, शब्दस्य सप्तमीविभक्तेः एकवचनान्तं भवति, अजातौ। ततः न जातिः अजातिः इति विग्रहः ज्ञातव्यः। तस्मिन् अजातौ, न जातिः अजातिः इति यदि तर्हि तस्याम् इति वक्तव्यम्। अतः अजातौ इति तत्र विग्रहः ज्ञातव्यः। समीचीनम्। आम्, प्रकृते किं किम् अनुवर्तते तत्सर्वं द्रष्टव्यम्।
परन्तु सूत्रं तथा नास्ति खलु। सूत्रं तु ब्राह्मो जातौ इति अस्ति अत्र मूले। ब्राह्मो अजातौ इति वृत्तिग्रन्थे मया दृश्यते। तथा तु न स्यात्, ब्राह्मो जातौ इत्येव स्यात्। एकक्षणं वृत्तिग्रन्थं सम्यक् पश्यामि। आम्, अत्र वृत्तिग्रन्थे मया सम्यक्तया दृष्टम्। अत्र पाठभेदः दृश्यते। क्वचित् वृत्तौ ब्राह्मो जातौ अर्थात् ब्राह्मो अजातौ इति पूर्वरूपपूर्वकं पठितम् अस्ति। परन्तु अर्थकरणसमये तु तत्र अजातौ इति नोच्यते, जातौ इति उच्यते। अतः सूत्रे मूलपाठः सूत्रस्य क्वचित् भ्रष्टः अस्ति इति भाति। तत्र कौमुदीग्रन्थेषु तु ब्राह्मो जातौ इत्येव अस्ति। पुनश्च एकत्र तदेव वृत्तिग्रन्थे एकत्र पश्यन्नस्मि, तत्र ब्राह्मो जातौ अर्थात् अवग्रहपूर्वकं पूर्वरूपपूर्वकं पठितम् अस्ति। तर्हि तस्य कः अर्थः? यत् ब्राह्मो अजातौ इति पूर्वरूपं तदैव स्यात् यदि निषेधः स्यात्। प्रथमावृत्तिग्रन्थे पश्यन्नस्मि, तत्र तु साक्षात् अजातौ इत्यनेन एव इत्येव तत्र आश्रितं वर्तते, जातिं परित्यज्य इत्येव, नाम निषेधः एव उक्तः वर्तते। तर्हि अस्मिन् सन्दर्भे पाठभेदाः सन्ति दृश्यमानाः। विस्तरेण तु भाष्ये इदं सूत्रं व्याख्यातम् अस्ति वा न वा इति एकवारं तत्र वयं द्रष्टुं शक्नुमः। अस्माकं तत्र नागेशवर्येण अत्र किमपि उक्तं वा इति सकृत् दृष्ट्वा अग्रे गच्छामः। नाम यथा अस्माकं पुरतः पाठः उपलब्धः वर्तते, तं पाठमाधृत्य, नाम सद्यः कौमुद्यां यः पाठः दृश्यते तत्पाठानुसारेण एव वयम् अग्रे यास्यामः। आम्, सत्यं पाठभेदः अस्ति, प्रबलः पाठभेदः अस्ति। तत्र नागेशः अत्र अधिकं तु न कथयति ब्राह्मो, परन्तु अवग्रहयुक्तं पाठं सः अपि लिखन् अस्ति। ब्राह्मो कथयति एकयोगत्वे अजातौ ब्राह्म इति निपात्यते इत्यर्थे अपि ब्राह्मणः न सिद्ध्येत्, अन् इति तु मपूर्व इति निषिद्धम्, अतः योगविभाग इति निपातनस्य असाधारणं प्रयोजनं केत्यत आह। अनपत्ये इति ब्राह्मो नारद, परन्तु अग्रे कथयति, पश्यन्तु, एवञ्च अत्र निपातनसामर्थ्यात् अपत्ये इति न सम्बध्यते, अजातौ इति असमर्थसमासः। समीचीनं समीचीनम्। अत्र मण्डूकप्लुत्या अपत्ये इति सम्बध्यते खलु। पुनः अपत्ये जातौ इति, तदाह अपत्ये जातौ इति। जातौ किं ब्राह्मो नारदः औक्षण इति। अतः पश्यन्तु, तत्र अजातौ इति असमर्थसमासः इति कथयति। एकत्र कः अयं नागेशः। पुनः अपत्ये जातौ इति, पुनः दीक्षितेन अपत्ये जातौ इति यदुक्तं तत्र जातौ इति आदाय अपि प्रत्युदाहरति। अतः सद्यः अत्र पाठभेदमेव पश्यामि, तथापि सद्यः अस्माकं पुरतः ब्राह्मो जातौ नाम पूर्वरूपरहितं
पूर्वरूपरहितः यः पाठः अस्माकं सविधे उपलब्धः अस्ति तमेव पाठमाधृत्य वयं पुरस्कृत्य वयम् अग्रे पश्यामः। सर्वं पठित्वा सर्वान्ते निर्णेष्यामः यदत्र ब्राह्मो अजातौ अर्थात् ब्राह्मः अजातौ इति अस्ति वा ब्राह्मः जातौ इति अस्ति वा भवतु नाम। तर्हि सद्यः जातौ इत्येव स्वीकुर्मः। जातौ इति जाति इति शब्दस्य सप्तम्यन्तं पदं भवति। ततः तत्र व्याख्यातारम् अनुसरामः। सः किं कथयति पश्यन्तु। ब्रह्मन् शब्दात् अपत्ये अणि नमपूर्वोपत्ये वर्मणः इति प्रकृतिभावनिषेधः जातौ एव इत्यर्थः फलति। एवं खलु। नाम ब्रह्मन् इति शब्दः सः तत्र अन् इति दृश्यते अन्ते एवं खलु। स च मपूर्वः अपि अस्ति। अतः तस्मात् अपत्ये अणि परतः नमपूर्वो इत्यनेन यः प्रकृतिभावनिषेधः उक्तः सः प्रकृतिभावनिषेधः जातौ गम्यमानायामेव भवति इति अर्थः फलति। समीचीनम्। कथयति तथा सति यदि एवं अर्थं स्वीकुर्मः तर्हि तथा सति ब्रह्मणः अपत्यं ब्राह्मणः इति जातिविशेषे न सिद्ध्येत्। एवं किल। ब्रह्मणः अपत्यं ब्राह्मणः इति जातिविशेषे न सिद्ध्येत्। कथं न सिद्ध्येत्। जातौ भवति इत्युक्तं खलु। प्राक्तनपङ्क्तिं पश्यन्तु। ब्रह्मन् पुनः पठन्तु। ब्रह्मन् शब्दात् अपत्ये अणि नाम ब्रह्मन् इत्यस्मात् शब्दात् यदा अपत्यार्थकः अणपरतः भवति तदा नमपूर्वो इति प्रकृतिभावनिषेधः प्रकृतिभावस्य निषेधः नाम सः अन् तत्र न तिष्ठति लोपं प्राप्नोति इत्यर्थः भवति। सत्यं लोपं प्राप्नोति। समीचीनं। कदा जातौ एव। सत्यं। तर्हि ब्राह्मणः इति जातिवाचकः शब्दः एवं खलु। ब्राह्मणत्वं पुरस्कृत्य ब्राह्मणे ब्राह्मणत्वं भवति इति आदाय। समीचीनं। तर्हि ब्रह्मणः अपत्यं ब्राह्मणः तर्हि अत्र जातौ सत्यां ब्राह्मणः इत्यत्र ब्रह्मन् शब्दात् अणि सति आदिवृद्धिः भवति। ब्राह्मन् मेलनेन ब्राह्मण अणत्वं भवति ब्राह्मण इति भवति। तर्हि ब्राह्मण इत्यत्रापि प्रकृतिभावनिषेधः स्यात् खलु। नाम अन् प्रकृत्या न तिष्ठेत्। प्रकृत्या यदि न तिष्ठेत् तर्हि ब्राह्मण इति रूपं न। तर्हि अन् इत्यस्य लोपः स्यात्। ब्राह्म ब्राह्म सुसस्य ऋत्विसर्गे सति ब्राह्मः इत्येव रूपं स्यात्। ब्राह्मणः इति तु न स्यात्। तर्हि कथयति जातिविशेषे न सिद्ध्येत्। समीचीनं। कथयति अग्रे नमपूर्वः इति प्रकृतिभावनिषेधे सति नस्तद्धिते इति टिलोपस्य दुर्वारत्वात् इति। नाम अयं निषेधः यदि प्रवर्तेत कः नमपूर्वोपत्तिवर्मणः क्व ब्राह्मण इत्यत्र तर्हि नस्तद्धिते इति टिलोपस्य तु वारणं न भवितुम् एव अर्हति। अतः जातौ एव प्रकृतिभावनिषेधः नमपूर्वे इत्यनेन विधीयमानः इति यदि उच्येत तर्हि ब्राह्मणः इति रूपं न सेत्स्यति इति एका आपत्तिः। समीचीनम्। एका समस्या।
अपरापि काचित् समस्या अस्ति। अपरा का समस्या अस्ति? कथयति किञ्च इत्यतः। कथयति किञ्च ब्रह्मदेवता अस्य ब्राह्मं हविः सास्य देवता इत्यस्मिन् अर्थे इति अर्थः अत्र विवक्षितः अस्ति। अपत्यार्थः न विवक्षितः अस्ति। ब्रह्मा देवता अस्य ब्राह्मं हविः इति न सिद्ध्येत्। कुतः? अग्रे कथयति नम पूर्वोपत्त्यवर्मणः इति प्रकृतिभावनिषेधस्य जातावेव इति नियमितत्वेन अनः इति प्रकृतिभावाट्टिलोप असम्भवात् इति। ब्रह्मा देवता अस्य इति ब्राह्मं हविः। ब्राह्मं हविः इत्यत्र जातित्वं नास्ति। जातित्वं नास्ति इति कृत्वा अत्र नमपूर्वो इत्यादि निषेधः यः उक्तः सः तु जातौ एव प्रवर्तते। ब्राह्मं हविः इत्यत्र जातित्वं नास्ति, अतः तस्य अत्र प्रवृत्तिः न स्यात्। प्रवृत्तिः यदि न स्यात् तर्हि अन् इत्यनेन प्रकृतिभावः स्यात्। प्रकृतिभावः यदि स्यात् तर्हि नस्तद्धिते इत्यनेन अन् इत्यस्य लोपः न स्यात्। तर्हि ब्राह्मं हविः इति रूपं न लप्स्यते, परन्तु ब्राह्मणं हविः इति रूपं लप्स्यते। समीचीनम्। अर्थात् यत्र तु ब्राह्मण इति प्रयोगः अपेक्षितः तत्र तु ब्राह्म इति प्रयोगः लप्स्यते। यत्र च ब्राह्म इति प्रयोगः अपेक्षितः तत्र ब्राह्मण इति प्रयोगः लप्स्यते इति तत्र अव्यवस्था जायमाना अस्ति। यदि ब्रह्मन् शब्दात् अपत्ये अणि नमपूर्वो इति प्रकृतिभावनिषेधः जातौ एव भवति इति अर्थं वयं ब्राह्मो जातौ इत्यस्य सूत्रस्य कुर्याम। एतदापत्तिद्वयं सम्यक् बुद्धौ अवधारणीयम्। एकवारं श्रुत्वा पठित्वा यदि नावगतं पुनः पुनः पश्यन्तु, पुनः पुनः च पठन्तु। अन्यथा अग्रे यत् समाधानम् उच्यमानम् अस्ति तस्य समाधानस्य अवगमनं न स्यात्। समीचीनम्। अतः अत्र अवधानं कर्तव्यम्। एकः विषयः इतोपि वक्तव्यः। मम टीकायां मम हस्ते यत् पुस्तकम् अस्ति, नाम मोतिलाल् बनारसिदास् इति प्रकाशने, सः ब्राह्मौ जातौ एवं रीत्या आरब्धवान् अस्ति सूत्रव्याख्यानं। तत् सम्यक् कुर्वन्तु। तत्र ब्राह्मो इति एकः एव ओकारः तत्र कर्तव्यः। ओकारद्वयम्, औकारः तत्र अनिष्टः। ब्राह्मो जातौ इत्येव कुर्वन्तु। भवतु नाम येषां पुस्तके इदं सम्यक् अस्ति तेभ्यस्तु नास्ति चिन्ता, तेषां तु नास्ति चिन्ता। अस्तु। एवं तर्हि एवं रीत्या अनिष्टापत्तिद्वयं नैव आपत्तिद्वयं, समस्याद्वयम् अस्माकं पुरतः उपस्थितं वर्तते। तर्हि कथयति अग्रे अत आह। किमाह तत्तु वक्ष्यते, परन्तु अत्र इदानीम् एतादृशसमस्याद्वये उपस्थिते कश्चन तादृशः उपायः कर्तव्यः येन ब्रह्मणः अपत्यं ब्राह्मणः इत्यपि सिद्ध्येत्। ब्रह्मा हविः अस्य ब्राह्मं हविः, नाम ब्राह्मम् इत्यपि रूपं तत्र सिद्ध्येत्। तदर्थं कः यत्नः, का युक्तिः? सा युक्तिः इदानीम् अग्रे चर्च्यते। किं कथयति व्याख्याता? अत आह योगविभाग इति मूले पश्यन्तु। आदौ एव कथयति
योगविभागोऽत्र कर्तव्यः नाम अत्र ब्राह्मो जातौ इति सूत्रे योगविभागः साधनीयः, योगविभागः कर्तव्यः। समीचीनम्। तत्र व्याख्याता कथयति ब्राह्मः इत्येकं सूत्रम् तत्र इनण्यनपत्ये इत्यतः अनपत्ये अणि इत्यनुवर्तते। समीचीनम्। तदाह ब्राह्म इति निपात्यते, अनपत्ये अणि नाम प्रथमं सूत्रं, सूत्रद्वयं क्रियते। योगः नाम सूत्रं, तस्य विभागः नाम पृथक्करणं, सूत्रद्वयकरणं। न चायं योगविभागः अस्माकं कृते नूतनः, योगविभागविषये वयं पूर्वमपि पठितवन्तः स्मः, बहुधा श्रुतवन्तः स्मः। समीचीनम्। एवं तर्हि सूत्रद्वयं, प्रथमं सूत्रं ब्राह्मः, तस्य कः अर्थः तदेव मूले पश्यन्तु। ब्राह्म इति निपात्यते, नाम ब्राह्म इति शब्दः निपात्यते अनपत्ये अणि, नाम अनपत्यार्थकः अण यदा परतः भवति तदा। समीचीनम्। इति सूत्रार्थः प्रथमस्य सूत्रस्य जायते। तेन किं सिद्ध्यति, किञ्च भविष्यति, तत्र पश्यन्तु व्याख्यातारं। तथा च ब्रह्मन् शब्दात् अनपत्ये अणि अन् इति प्रकृतिभावनिवृत्तेः टिलोपः फलितः इति मत्वा उदाहरति। एवं खलु। नाम ब्राह्म इति शब्दस्य निपातनं कृतं। कीदृशं तद् निपातनम् अस्ति? प्रकृतिभावनिवृत्तिपूर्वकं निपातनम् अस्ति तत्। नाम तत्र प्रकृतिभावः नास्ति। तत्र मूलशब्दः कः? ब्रह्मन्। तत्र प्रकृतिभावस्य निपातनस्य नाम निपातनवशात् तत्र प्रकृतिभावनिवृत्तिः क्रियते। अर्थात् अन्यः वर्तते तस्य न स्तध्यते इत्यनेन लोपः भवत्येव। तर्हि टिलोपः फलितः इति मत्वा उदाहरति। किम् उदाहरति? ब्राह्मं हविः इति यञ्च प्रयोगमादाय अस्माभिः द्वितीया आपत्तिः प्रकटिता आसीत्। कथयति अग्रे, ब्रह्मा देवता अस्य। ब्रह्म इत्यत्र ब्रह्म इति पाठः अपि दृश्यते बालमनोरमायाः। स च पाठः नाम उभयतः अपि पाठे सङ्गतिः भवितुमर्हति। यदा नपुंसकलिङ्गे ब्रह्मशब्दे, नपुंसकलिङ्गे ब्रह्म इति पदं यत् श्रूयते तत्रापि ब्रह्मन् इत्येव शब्दः। पुल्लिङ्गे ब्रह्म इति यत् श्रूयते तत्रापि ब्रह्मन् इत्येव शब्दः। अतः पाठद्वयेपि स्वीकारे नास्ति अव्यवस्था। भवतु। तर्हि ब्रह्मा देवता अस्य इति विग्रहः, सास्य देवता इत्यण्। समीचीनम्। सास्य देवता इत्यनेन तत्र अण् इति प्रत्ययः क्रियते इत्यस्मिन् अर्थे। तर्हि पश्यन्तु, ब्रह्मन् अण्, अनपत्यार्थकः अण् परतः वर्तते। अतः टिलोपः अत्र भवत्येव। नाम नमपूर्वोपत्त्यप्रमाणः इति न प्रवर्तते। एवं खलु। किमुक्तं? नमपूर्वः अन् प्रकृत्या न स्यात्। आम्, नमपूर्वोपत्त्यप्रमाणः इति प्रवर्तते इत्यर्थः निपातनवशात्। यतः प्रकृते अन्नापेक्षितः, अन् इत्यस्य टिलोपः एव अपेक्षितः। अतः न स्तध्यते इति सावकाशः भवतु, एतदर्थमत्र निपातनम्। समीचीनम्। अयञ्च अर्थः योगविभागेन लब्धः।
न चत्र न पूर्वो नमपूर्वो इत्यनेनैव सिद्धिः। कुतः? यतः तत्र अपत्ये इत्युक्तम्, अत्र तु अनपत्ये इत्युच्यते इति भेदः। अतः नमपूर्वो इत्यनेन अत्र सिद्धिः न शङ्क्या इत्यपि बुद्धौ स्थापयन्तु। एवं तर्हि ब्रह्मन् अण् टिलोपः ब्रह्म आदिवृद्धिश्च ब्राह्म ब्राह्म सु तस्य स्थाने अम्, यतः हविः इत्यस्य विशेषणम् अस्ति। किं? ब्राह्मं। हविः इति नपुंसकलिङ्गे, अतः ब्राह्मशब्दः अपि अत्र विशेष्यलिङ्गं नपुंसकलिङ्गं गृहीष्यति। अतः ब्राह्मं हविः इति तत्र साधनीयम्। समीचीनम् इति प्रथमस्य सूत्रस्य प्रयोजनम्। अग्रे कथयति ततः जातौ इति मूले पश्यन्तु। ततः जातौ नाम द्वितीयं सूत्रं कथयति। ततः ब्राह्म इति सूत्रात् पृथगेव जातौ इति सूत्रं कर्तव्यम् इत्यर्थः। कस्य? मूले उक्तस्य ततो जातौ इति वचनस्य। कथयति इह नमपूर्वोपत्त्यवर्मणः इति सूत्रात् अपत्ये इति प्रकृत्यैकाचित्यतः प्रकृत्या इति च अनुवर्तते। योगविभागबलादेव लक्ष्यञ्च दृष्ट्वा लक्ष्यानुसारिणी अत्र अनुवृत्तिः ग्राह्या। ब्राह्मः इति सूत्रे अस्माभिः इनण्यनपत्ये इत्यतः अनपत्ये इति गृहीतम्। अत्र च नमपूर्वोपत्त्यवर्मणः इत्यतः अपत्ये इति अनुवृत्त्या स्वीकृतम्। एवं खलु? एवञ्च तदाह सूत्रार्थम् आह किमाह? मूले पश्यन्तु। अपत्ये जातौ अणि। तत्र अग्रे कथयति अपत्ये जातौ अणि ब्रह्मणः टिलोपः न स्यात् इति। समीचीनं। तर्हि तत्र रूपं साध्यते ब्रह्मणः अपत्यं ब्राह्मण इति। अयमर्थः तत्र टिलोपः न स्यात् इति उक्तं खलु। नाम तत्र भेदः अस्ति नमपूर्वोपत्त्यवर्मणः इत्यत्र अपि च अस्मिन्नपि। नमपूर्वोपत्त्यवर्मणः इत्यनेन किमुच्यते? मपूर्वः अन् प्रकृत्या न स्यात् इति। नमप्रकृतिभावः न भवति। अत्र किमुच्यते? अपत्ये जातौ अणि ब्राह्मणष्टिलोपः न स्यात्। तत्र प्रकृतिभावः न स्यात् इत्युच्यते। एतेनापि टिलोपः न स्यात् नाम स एव अर्थः। प्रकृतिभावः न स्यात्। नैव टिलोपः न स्यात्, प्रकृतिभावः न स्यात् इत्यनयोः कश्चन भेदः अस्ति वा? चिन्तनीयम्। पुनः पश्यामः। नमपूर्वोपत्त्यवर्मणः इत्यनेन किमुच्यते? मपूर्वः अन् प्रकृत्या न स्यात् अपत्ये अणि इति। नाम प्रकृतिभावः न भवति, अर्थात् टिलोपः भवति इत्यर्थः। समीचीनम्। एतेन तु किम् उच्यते? अपत्ये जातौ अणि ब्राह्मणष्टिलोपः न स्यात्। नाम टिलोपः यः अस्ति सः न स्यात्। नाम प्रकृतिभावः भवत्येव इत्यर्थः। अन् प्रकृत्यैव तिष्ठति इत्यर्थः। अन् इत्याख्यस्य टिभागस्य लोपः न भवति इत्यर्थः। अतः एव ब्रह्मणः अपत्यं ब्राह्मणः जातौ इति च उक्तम्।
अणि परतः अपत्यार्थके अणि च परतः इत्यपि उक्तं। समीचीनं। कथयति व्याख्याता ब्रह्मणः सकाशात् सजातीयायां भार्यायाम् उत्पन्नः इत्यर्थः। समीचीनम्। अतः एव ब्राह्मणः इति जातित्वं भजते। अतः ब्रह्मणः तत्र ब्रह्मन् शब्दात् अणप्रत्ययः योगविभागः कृतः। तस्मादनन्तरं द्वितीयं सूत्रं च यद्लब्धं जातौ, तस्य सूत्रस्य अर्थानुसारम् अत्र अपत्ये जातौ अणि ब्रह्मन् शब्दस्य टिलोपः न भवति, आदिवृद्धिः भवति। ब्राह्मन् ब्राह्मण अणत्वं ब्राह्मण सुप्रत्ययः सस्य ऋत्वे विसर्गे सति ब्राह्मणः इति रूपं सिद्ध्यति। योगविभागः इष्टसिद्ध्यर्थपरकः इति अव्ययं विभक्ति इत्यादि सूत्रपठनसमये मूले एव ग्रन्थकारेण उक्तमासीत् खलु। अतः अत्रापि अस्माभिः अजातौ जातौ च उभयत्रापि रूपसिद्धिः क्रियते। समीचीनं। कथयति योगविभागस्त्वयं भाष्ये स्पष्टः। नाम अयं योगविभागः भाष्ये स्पष्टः भवति इति। समीचीनं। तर्हि एतावता किं निर्णीतं भवति? यत् प्रकृते ब्राह्मः जातौ इति पाठः एव वरः। इति सद्यः आयातम्। अजातौ इति पाठे तु स्वारस्यं चिन्तनीयम् इतोपि। अथवा ते ब्राह्मः अजातौ इति आदाय तत्र योगविभागं प्रतिपादयन्ति वा इति। परन्तु तथा न स्यात्। यतः तत्र भाष्ये यथा उक्तं वर्तते तदनुसारम् अस्माभिः तत्र प्रवर्तनीयं भवति। आम्, अत्र संशयनिवृत्त्यर्थम् अहं भाष्यस्य अपि एकवारं पाठं पठितुम् इच्छामि। भाष्ये तत्र अजातौ इति दृश्यमानं वर्तते। अस्तु, पश्यामः। इतोपि विषयः अयं रुचिकरः जायमानः अस्ति। किं कथयति? ब्राह्मो जातौ नाम तत्र अवग्रहः दृश्यते मध्ये, अर्थात् पूर्वरूपं दृश्यमानं वर्तते। कथयति अग्रे, अथ किमिदं ब्राह्मस्य अजातौ अनः लोपार्थं वचनम् आहोस्विन्नियमार्थम् इत्युच्यते। अग्रे कथं वा अनः लोपार्थं स्यात् कथञ्च नियमार्थम् इति उक्त्वा अग्रे कथयति, यदि तावत् अपत्ये इति वर्तते ततः नियमार्थम् अथ निवृत्तं ततो लोपार्थं किमिदमिति ततः कथयति, अत उत्तरं पठति ब्राह्मस्य अजातौ लोपार्थं वचनं क्रियते। अपत्ये इति निवृत्तं तत्र प्राप्तविधाने प्राप्तप्रतिषेधः, तत्र प्राप्तस्य टिलोपस्य विधाने प्राप्तस्य प्रतिषेधो वक्तव्यः ब्राह्मणः। ततः न वा पर्युदाससामर्थ्यात् न वा वक्तव्यः किं कारणं पर्युदाससामर्थ्यात् पर्युदासोऽत्र भविष्यति। अस्त्यन्यत् पर्युदासे प्रयोजनं किं या जातिश्च नापत्यं ब्राह्मी औषधिरिति न वै अत्रेष्यते अनिष्टं च प्राप्नोति इष्टं च न सिद्ध्यति। ततः
एवं तर्ह्यनुवर्तते अपत्ये इति नात्र अपत्ये इत्यनेन निपातनम् अभिसम्बध्यते ब्राह्म इति निपात्यते अपत्ये जातौ इति किं तर्हि प्रतिषेधो अभिसम्बध्यते ब्राह्म इति निपात्यते अपत्ये जातौ नेति। एवं रीत्या सूत्रे अजातौ इत्येव पाठः दृश्यमानः वर्तते, परन्तु तत्र एतादृश नाम तत्र युक्तिभिः उभयत्र तत्र निर्वचनं कृतं वर्तते, ब्राह्मण इत्यस्य ब्राह्म इत्यस्य च। अत्र तावत् ब्राह्मः जातौ इति पाठमादाय निर्वचनं कृतं वर्तते कौमुद्यां। युक्तिस्तु जातौ इति ब्राह्मो जातौ इति सूत्रमादाय अपि प्रतिपादयितुं शक्या। अजातौ इति पाठपक्षे भाष्ये यथा युक्तिः प्रदर्शिता वर्तते तद्वदपि युक्तयः प्रदर्शयितुं शक्यन्ते। नाम उभयथा पाठे सत्यपि इष्टसिद्धिर्जायते इति अहं सद्यः भाष्यं दृष्ट्वा अवगच्छन्नस्मि, अनुमानं कुर्वन्नस्मि। इतोपि सूक्ष्मतया भाष्ये तत्र कैयट नागेशपूर्वकं व्याख्यानं पठित्वा इतोपि सूक्ष्मतया अत्र निर्णयः कर्तुं शक्यते। अतः तत्र प्रथमावृत्तिकारेण अजातौ इति योऽयं पाठः कृतः सः पाठः युज्यते तमाम् इत्येव वक्तव्यम्। एवं खलु अधिकविस्तारार्थं तु भवन्तः महाभाष्यमेव उद्घाट्य पश्येयुः स्वयमपि। सद्यः कौमुद्याः अनुगुणं यावत् चिन्तनम् एतत् सूत्रमादाय वर्तते तावत्तु अस्माभिः कृतमेव इति तत्र बुद्धौ स्थापनीयं भवतु। नाम एवञ्च अत्रैव इदं सूत्रम् अस्माभिः उपसंह्रियते। ततः वयम् अग्रिमं सूत्रं प्रति प्रविशामः। अष्टाध्याय्यां तावत् तत्र ब्राह्मो जातौ इति सूत्रानन्तरं सूत्रं भवति कार्मस्ताच्छील्ये इति। परन्तु वयं ततः अपि अग्रिमं सूत्रम् इदानीं कौमुद्यां पठिष्यामः। कार्मस्ताच्छील्ये अन्यत्र व्याख्यातं स्यात् ग्रन्थकारेण। इदानीं वयम् अग्रे सूत्रं पठामः औक्षमनपत्ये इति। तत्र सूत्रे द्वे पदे भवतः प्रथमं पदं भवति औक्षं नपुंसकलिङ्गे प्रथमाविभक्तेः एकवचनान्तम् इदं भवति। द्वितीयं पदं भवति अनपत्ये इति। तत्र न अपत्यम् अनपत्यं तस्मिन् अनपत्ये भस्य इत्यस्य अधिकारे इदं पठितं भवति। अङ्गस्य इत्यपि अत्र अधिकारः वर्तते। समीचीनं। किं कथयति व्याख्याता तत् पश्यामः। शेषपूरणेन सूत्रं व्याचष्टे। यावान् भागः यावद् वाक्यं सूत्रार्थस्य पूर्णाय अपेक्षितं तावन्तमेव वाक्यं मूलसूत्रेण सह योजयित्वा सूत्रार्थं व्याख्याति इत्यर्थः। किं कथयति पश्यन्तु। मूले व्याख्याता किं कथयति अणिटिलोपो निपात्यते इति मूले पश्यन्तु। अणिटिलोपः निपात्यते इति नाम तत्र वस्तुतः मूलशब्दः अत्र अस्माभिः पठितः भविष्यति उक्षन्। उक्षा उक्षाणौ उक्षाणः इति नकारान्तः शब्दः भवति। नाम उक्ष
औक्षन् इत्यस्मात् शब्दात् परतः अण् इति प्रत्ययः खलु भवति। तस्य टिलोपस्य निपातनं क्रियते, नाम तदेव अन् इत्यनेन प्रकृतिभावः अत्र प्राप्तः भवति। तस्य प्रकृतिभावस्य निषेधः भवति, नाम टिलोपः एव अत्र अभीष्टः भवति, यतः औक्षम् इति रूपं साधने। समीचीनं। कथयति व्याख्याता अग्रे तदेव। अन् इति प्रकृतिभावापवादः इति भावः इति तद् उक्तमेव मया। समीचीनं। रूपं किम्? औक्षम् इति, औक्षं पदम् इति। कः भवति उक्षा? वृषभस्य नामान्तरं भवति। यद्यपि वेदे भिन्नार्थः भवति, वेदे उक्षन् इति शब्दस्य अन्य अर्थः, तदर्थं निरुक्तादयः वैदिककोशाः द्रष्टव्याः। लोके तावत् वृषभार्थः, बलिवर्दो वा। तर्हि तत्र उक्षणः इदम् अस्मिन् अर्थे, तस्येदम् इत्यनेन अण् प्रत्ययः। उक्षन् आदिवृद्धिः टिलोपः। केन? औक्षमनपत्ये इत्यत्र निपातनवशात् टिलोपः। अतः औक्ष अन्तु लुप्तः, औक्ष औक्ष सु अम् पूर्वरूपम् औक्षम्। कुतः? यथा पदम् इति विशेषणम् अस्ति तत्र उदाहरणे। पदं नाम तस्य पदचिह्नं। यथा उक्षा कर्षणवेलायां क्षेत्रे चलति खलु, तदा क्षेत्रे मृदि तस्य पादस्य पतनेन तत्र चिह्नविशेषः जायते। अतः तच्चिह्नम् औक्षं चिह्नम् अथवा औक्षं पदम् इति उदाहरणस्य अर्थसङ्गतिः अपि कर्तुं शक्यते। समीचीनम्। अग्रे कथयति अनपत्ये किम्? नाम एतद् यद् निपातितं तद् अनपत्ये एव। टिलोपः यः निपातितः सः अनपत्यार्थे एव। अपत्यार्थे तु टिलोपः न भवति, प्रकृतिभावः एव भवति। कुतः? इनण्यनपत्ये इत्यतः अनपत्ये इति तत्र अनुवृत्तम्। अतः तत्र तु औक्षण इत्येव भवति। कथयति अग्रे, अपत्ये अणि, व्याख्यातारं पश्यन्तु। अपत्ये अणि टिलोपाभावे अल्लोपः इति भावः। समीचीनम्। एवं खलु? तर्हि तत्र उक्षन् शब्दात् अपत्यार्थे अन् प्रत्ययः, उक्षन् अण् प्रत्ययः, उक्षन् अण् आदिवृद्धि औक्षन् अ। अपत्यार्थे तु अन् इति प्रकृतिभावः प्रवर्त्स्यति एव। अतः औक्षन् अ इत्यवस्थायां तत्र क्ष इति, नाम अन् इत्यस्य यः अकारः अस्ति तस्य लोपः यदा भविष्यति, समग्रस्य टिभागस्य लोपः न उच्यते। टिभागः यः वर्तते अन्, तस्य अकारस्य यदा लोपः भविष्यति तदा खलु औक्ष्ण औक्ष्णत्वम् औक्ष्ण सुप्रत्ययः सस्य ऋत्वविसर्गे सति औक्ष्णः इति रूपं तदैव खलु सेत्स्यति, अन्यथा सिद्धिः भवितुं नार्हति। परन्तु तत्र अस्ति कश्चन पूर्वपक्षः।
स च पूर्वपक्षः अस्माभिः श्वः पठिष्यते, तस्य च समाधानम् अग्रिमेण सूत्रेण करिष्यते। अद्यतनपाठः तावत् अत्रैव उपसंह्रियते। मङ्गलम्। मुनित्रयं नमस्कृत्य धृतिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। एवञ्च तत्र अपत्याधिकारप्रकरणस्य अयं 32 पाठः सम्पन्नतां गतः। अग्रिमे पाठे पुनः मिलामः। नमः सर्वेभ्यः श्रोतृभ्यः।